अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वामिदेव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्वन्यैर्महर्षिभिर्हरदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य द्वाषष्ठः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र सर्वादौ अस्माभिः सूत्रं पठितं विड्बनोरनुनासिकस्य इति। तत्र विड्बनोः प्रत्यययोः परतः अनुनासिकान्तं यदङ्गं तस्य आकारान्तादेशः भवति इति एतस्य सूत्रस्य अर्थः दृष्टः। विजायतेति विजावा इति तत्र वि उपसर्गपूर्वकात् जनीप्रादुर्भावे इति धातोः अन्येभ्यो विदृश्यन्ते इति सूत्रेण वनिक् प्रत्ययपक्षे इदं तत्र रूपम् अस्माभिः साधितम्। एवमेव ओण् इति धातोः तत्र वनिप् प्रत्यये कृते अवावा इति रूपं साधितम्। ततः विच् प्रत्ययपक्षे विच् प्रत्ययसन्दर्भे तत्र रोष रेष इति आभ्यां शब्दाभ्यां रुष ऋष इति आभ्यां शब्दाभ्यां तत्र क्रमशः रोट् रेट् इति रूपद्वयं साधितं। किञ्च सु इति उपपदे गणसङ्ख्याने इति धातोः निजन्तात् तत्र विच् प्रत्ययं कृत्वा सुगण इति रूपमपि अस्माभिः साधितं। यः सम्यक् गणकः भवति गणनां करोति सः सुगणः भवति इति तत्र पठितम्। तदनन्तरम् अस्माभिः सूत्रं पठितं क्विप् च धातुभ्यः क्विप् इति प्रत्ययः अपि दृश्यते इति अस्य सूत्रस्य अर्थः दृष्टः। सत्सु दिशद्रुह इत्यादि पूर्वं सूत्रं यत् पठितं क्विप् विधायकं तत् अस्य क्विप् च इति सूत्रस्य एव प्रपञ्चनम् अथवा विस्तारः भवति इति तत्र पठितम्। ततः तत्र उखायाः स्रंसते इति अर्थे उखास्रत् उखा इति उपपदे स्रंसु धातोः क्विप् प्रत्यये उखास्रत् इति रूपं साधितम्। पुनः तत्र पर्ण इति उपपदे सति भ्रंसु धातोः पर्णद्धत् इति साधितम्। वाह इति उपपदे भ्रंशु धातोः वाह भ्रट् इति रूपं साधितम्। इमानि रूपाणि अस्माभिः इमानि सूत्राणि सोदाहरणानि अस्माभिः गते पाठे पठितानि। द्वाषष्ठः एषः पाठः आसीत् गते बुधवासरे। अधुना तावत् अस्माकं क्रमे तत्र त्रिषष्टः अथवा त्रिषष्टितमः पाठः वैयाकरणसिद्धान्तकौमुद्याः पूर्वकृदन्तप्रकरणस्य अस्य आरब्धः भवति। तत्र इदानीं ग्रन्थकारः कृत् प्रत्ययसम्बद्धां काञ्चित् णत्वव्यवस्थाम् अत्र कर्तुम् आरभते। तदर्थम् णत्वप्रकरणस्य सूत्रं स्वीकृत्य अत्र विचारयति। सूत्रमस्ति अन्तः इति त्रिपादीस्थं सूत्रं भवति। सूत्रे एकमेव पदम् अस्ति। तत्र
अनितेः इति लभ्यते। अनितेः इति किमस्ति सूत्रम्? अन्तः एकक्षरम्। अन्तः। अन्तः। अतः बहूनि सूत्राणि सन्ति, त्रिवाद्याः एतत् सूत्रं भवति। सत्यम्। अव्यवहितं प्राक्तनमेव सूत्रं वर्तते अनितेः इति। तस्य कः अर्थः इति चेत् अनितेः नकारस्य उपधायाः निमित्तात् उत्तरस्य णोपदेशः भवति। अन् इति धातुः अस्ति तत्र। अनप्राणने इति धातुः भवति। अस्तु। आम्, तर्हि प्रकृते हम्म, आम्, अन्यत् किं किम् अनुवर्तते? रसाभ्यां नोणः समानपदे इत्यतः रसाभ्यां नोणः इति अनुवर्तते। अट्कुवाङ्मोऽयवायेपि इति तु अस्ति एव। उपसर्गादसमासे पिणोपदेशस्य इत्यतः उपसर्गात् इति च लभ्यते। ततः सूत्रार्थः द्रष्टव्यः। तत्र पदान्तस्य अनितेः नस्य अन इति धातुः, तस्यत्र स्तिपानिर्देशः कृतः अस्ति। अनप्राणने इति धातुः भवति। नाम अन् इति धातुः यः अस्ति तस्य यः नकारः सः यदा पदान्ते भवति तदा तस्य णत्वं भवति, णत्वं स्यात्। उपसर्गस्थात् निमित्तात् परश्चेत् यदि सः नकारः कस्माच्चित् उपसर्गात् परे अस्ति अपि च उपसर्गे निमित्तम् अस्ति, नकारस्य णत्वार्थं निमित्तद्वयं सूत्रकारेण उक्तं, रेफः शकारः च। तृतीयः निमित्तवर्णः तु वार्तिककारेण उक्तः ऋकारः इति। हम्म, तर्हि तदेव अन्न इति यः धातु तस्य अन्ते भवेत् एषः नकारः। एवं खलु? अपि च तत्र अनितेः इत्यस्ति खलु? तत्सूत्रं किं वदति महोदय? अनितेः तु किमपि नास्ति। नाम तत्र अनितेः नकारस्य उपसर्गस्थात् निमित्तात् उत्तरस्य णकारादेशः भवति प्राणिति इति। अस्मिन् सूत्रे तु अन्तः इत्यस्मिन् तदपि अनितेः इति नास्ति वा? किम् अस्ति? अन् धातुतः अस्ति। हम्म। तत्र तु अनितेः इत्युक्ते तत्र तिङन्तं स्वीकृतं वा? तत्र किम् अस्ति अनितेः नकारस्य तत्र इत्युक्ते? स्थिपा निर्देशः अस्ति। तदपि अन् धातु एव अस्ति किल? तत्र आमां। द्वयोः भेदः कः अस्ति? न न, धातु समानः एव। परन्तु अन्धातु एव अस्ति। हा तदपि नत्वविधायकं सूत्रमेव अस्ति किल? अनप्राणने अस्ति, पश्यन्तु अस्य रूपाणि एवं भवन्ति। अनिति, अनितः, अनन्ति। अस्तु। मम प्रश्नः अस्ति सूत्रद्वयं किमर्थं तत्र तदपि नत्वविधायकं सूत्रम् अस्ति किल? हा, तदेव अत्र अनितेः नकारस्य उपसर्गात् निमित्तात् उत्तरस्य णकारादेशः भवति इति इति अनितेः सूत्रस्य विवरणम् अस्तु। उदाहरणमस्ति। प्राणिति प्र उपपदे प्र उपसर्गपूर्वकात् अनिति इति तिङन्तं क्रियापदं परतः अस्ति। अतः अत्र विद्यमानस्य नकारस्य णत्वार्थम् इदं सूत्रम्। सत्यं समीचीनम्। समीचीनं। इदं तु यद्वयं सूत्रं पठन्तः स्मः अधुना, अन्तः एतत् पदान्तस्य इति निषेधस्य निषेधस्य बाधकः। यथा एतद् भवति खलु, रामान् इति अस्ति। रामान् इत्यत्र अट्कुवाङ्मं व्यवायेपि इत्यनेन नकारस्य णत्वं प्राप्तं भवति, परन्तु पदान्तस्य इत्यनेन निषेधः क्रियते। अस्माभिः एकम् उदाहरणम् अधुना चिरेण साधयिष्यते। प्राण, तत्र स्थितिः भवति प्र अन मेलनेन जायते प्राण इति जायते, प्रा न इति जायते। तर्हि तत्र प्राण इति स्थिते
अनितेः इत्यनेन सूत्रेण प्राप्तं यद् णत्वं नकारस्य स्थाने तस्य निषेधः पदान्तस्य इति सूत्रेण प्राप्तः भवति यतः अत्र नकारः पदस्य अन्ते अस्ति। सत्यं। अतः पदान्तस्य प्राप्तः एषः निषेधः अत्र नापेक्षितः नाम णत्वम् अत्र अपेक्षितमेव। ओ अतः अन्तः इति पदान्तस्य इति निषेधस्यापि बाधनाय अन्तः इति सूत्रम् आरभ्यते। निषेधस्य निषेधः एषः अथवा निषेधस्य बाधः एषः। निषेधस्य बाधः नाम कः? पुनः उत्सर्गस्य प्रतिप्रसवः, उत्सर्गस्य प्राप्तिः इति। उत्सर्गः कः? अनितेः नाम तेन अणत्वं भवति। बाधकः कः? नाम तस्य निषेधः कः? पदान्तस्य इति। पुनः पदान्तस्यापि अत्र प्रवृत्तिः न भवतु, णत्वं भवतु इत्येतदर्थमन्तः इति सूत्रम् इति भावः। अस्तु। तत्र प्रश्नः अस्ति महोदय, तत्र यतोहि तत्र प्राप्तं किल, नत्वं प्राप्तं न प्राप्तं वा? प्रा इति उपसर्गात् इत्यनेन पदद्वयम् अस्ति इति मत्वा तत्र रसाभ्यां नूनः अट्कुप्वाङ्नुम् व्यय न किमस्ति आम् आम् अट्कुप्वाङ्नुं आम्। व्यगायेपि इति सूत्रेण न प्राप्तं किल? न प्राप्तम्, ओ अनितेः अस्तु इत्यनेन अस्तु, प्राप्तम्। एवं वा? अस्तु अस्तु, अवगतम् अवगतम्, अधुना अवगतम्। गतसूत्रं यदस्ति अनितेः तेन तु प्राप्तं भवति खलु, यतः तस्य सर्वाणि निमित्तानि सन्ति अत्र। हा, तत्र किमर्थम् अनितेः इति रचितम् इति एव जिज्ञासा जाता। अस्तु, अधुना स्पष्टमस्ति। तस्य तु प्राणिति इत्यादिषु प्रयोजनम्। यतः प्र अनिति इति स्थिते अनिति इति तिङन्ते क्रियापदे नकारः पदान्तस्थः नास्ति, णत्वं तत्र अपेक्षितम्। अतः तत्र अनितेः इति सूत्रस्य अपेक्षा अस्ति। अत्र तु अनितेः तस्य निमित्तानि यद्यपि सन्ति परन्तु तस्य अपवादः अस्ति पदान्तस्य। तस्यापि बाधनाय एतस्य सूत्रस्य अपेक्षा अस्ति इति भावः। अस्तु महोदय, अवगतम्। आम्। तर्हि पश्यन्तु, हे प्राण इति अस्ति अत्र रूपम्, सम्बोधने अस्ति एतत्। तदेव प्र उपसर्गपूर्वकात् अनपराणने इति धातुः भवति, अन् इति नकारान्तः सः धातुः, क्विप् च इत्यनेन क्विप् प्रत्ययः भवति, प्र अन्। सवर्णदीर्घः कुर्मः, प्रान् इति जायते, ततः सुप्रत्ययो भवति। तस्य सुप्रत्ययस्य तु प्रकृते लोपः भवति। हल्ङ्याभ्यो दीर्घात्सु वृक्तं हल् इत्यनेन लोपः वक्तव्यः। तर्हि किमवशिष्टं? हे प्रान्, तत्र अणत्वमिदं भवति। तर्हि हे प्राण इति दोषः अस्ति वा महोदय? न अकारान्तः प्राण इति शब्दः स्वीकृतश्चेत् सः भिन्नः विषयः। अस्तु, एषः शब्दः अपि समीचीनमस्ति, एषः तु हलन्तः शब्दः। परन्तु अर्थः तु समानमेव अस्ति किल तत्रापि? हा, शक्यते किञ्चित् भेदः स्यात्। अस्तु। हम्म। तत्र अनधातोः अच् प्रत्ययः अथवा घञ् प्रत्ययः तथा स्यात्। समानः एव स्यात् यतः अत्रापि क्विप् प्रत्ययः अस्ति। अच् प्रत्ययः प्राण इत्यत्र कृतश्चेत् तत्र अपि कर्तृर्थः एव स्यात्। प्रकृते क्रियमाणः अस्ति चेत् क्विप् प्रत्ययः अस्यापि कर्ता इत्येव अर्थः अस्ति। तदेव प्राणिति, जीवति, बहुकालम् इति प्राणः इति प्राणशब्दस्य व्युत्पत्तिः प्रउत्तरपूर्वात् अनधातोः अच् प्रत्ययः एव प्रदर्शितः अस्ति शब्दकल्पद्रुमादौ अपि। अतः समानः अर्थः, अकारान्तस्यापि अयमेव अर्थः, हम्म। हलन्तस्यापि स एव अर्थः। अस्तु अस्तु। ततः हे प्राण नाम तदेव हे प्राण इति रूपं सिद्धं भवति। हम्म, आम्, प्राण प्राणो प्राणः एवं रूपाणि भवेयुः हलन्त पुल्लिङ्गशब्दवत्। व्याख्याता किमपि कथयति वा? हे प्राण प्रपूर्वादुदन्तात् सम्बोधनयोजनस्य हल्ङ्यादिलोपः पश्यन्तु।
हल्ङ्याभ्यो इत्यादिना लोपः नस्य णः न लोपस्तु न आम् प्रान् इत्यत्र नकारः अस्ति खलु तस्य नकारलोपः तु न भवति नङि सम्बुद्ध्योः इति निषेधात् तेन तस्य निषेधः क्रियते यद्यपि न लोपः प्रातिपदिकान्तस्य इत्यस्यापि सर्वाणि निमित्तानि सन्ति प्रान् इति स्थिते परन्तु निषेधः अस्ति न ङि सम्बुद्ध्यो सम्बुद्धिः परतः अस्ति अतः सः निषेधः न प्रवर्तते अग्रे किमस्ति पश्यामः मित्रशीः तत्र शास इत् अर्थः शास इदं हलोः कः अस्य सूत्रस्य अर्थः नाम शास् इति धातोः यः आकारः अस्ति तस्य स्थाने इकारादेशः जायते शिस् इति जायते अङ्हलोः अङ् प्रत्ययः हल् वा कश्चन परतः भवति तदा प्रकरणान्तरे इदं सूत्रं पठ्यते अत्र अग्रिम यः शब्दः विचार्यमाणः अस्ति तस्य शब्दस्य सिद्धिदृष्ट्या सूत्रमिदं स्मारितम् मित्राणि स्यास्ति इति मित्रशीः इति रूपं साधनीयमस्ति शासु अनुशिष्टौ एषः धातुः भवति एषः शास् इत्यत्र यस्य शास्ति इति रूपं भवति शासु अनुशिष्टौ अनुशिष्टिः नाम अनुशासनम् नाम मित्राणि यानि सन्ति तेषु अनुशासनं करोति यः मित्रेषु एव अन्यतमः सः अथवा सा मित्रशीः भवति पुल्लिङ्गे चेत् मित्रशीः इति भवति तर्हि मित्र इति कर्मण्युपपदे शासधातोः क्विप्च इत्यनेन तत्र क्विप् प्रत्ययः भवति तदनन्तरम् एतत् सूत्रं यदत्र अस्ति शास इदं हलोः क्विपः तु सर्वलोपः भवति इति वयं जानीमः एव तर्हि शास इदं हलोः इत्यनेन सूत्रेण शासः यः आकारः तस्य स्थाने ईकारः भवति अतः मित्रशिस् ततः अत्र षत्वम् अपि भवति मित्रशिस् इति अस्ति खलु किमस्ति शासि वसि घसीनाञ्च तदपि एकं सूत्रं प्रकरणान्तरे पठितम् अस्ति सकारस्य षकारः मूर्धन्यः भवति शिष मित्रशिष इति जायते ततः सुबुत्पत्तिः जायते तदनन्तरं हम्म, षत्वं तु इदं ससजुषोरुः इत्यनेन सूत्रेण असिद्धं भवति ससजुषोरुः अत्र सकारमेव पश्यति अतः मित्रशिस् इति अवस्थायां ससजुषोरुः इत्यनेन अस्य सकारस्य रेफः क्रियते का स्थितिः जायते मित्रशिर् रु इति स्थिते र्वोरुपधाया दीर्घ इकः इति सूत्रं प्रकरणान्तरे पठितं तेन सूत्रेण मित्र नाम शकारोत्तरवर्ति यः रेफः अस्ति तस्य दीर्घः क्रियते मित्रशीर् सु हल्ङ्याभ्यो दीर्घासु विभक्तमहलित्यनेन सोः लोपः भवति रेफस्य विसर्गः भवति मित्रशीः मित्रशिशौ मित्रशिशः एवम् अत्र रूपाणि भवन्ति प्रथमाविभक्तेः एकवचने मित्रशीः इति भवति तदेव शासेः पुरुषाग्नङ्गृत्युदायत्वं रोवति दीर्घः मित्रशिशौ इत्यादौ अपदान्तत्वः द्विवचने किं रूपं मित्रशिशौ मित्रशिशः इति अन्यानि अपि रूपाणि अत्र द्रष्टुं शक्यन्ते सम्यक् स्पष्टं वा मान्यः आं महोदय स्पष्टमस्ति हम्म, तत्र वौरुपधा दीर्घः इकः हम्म, रेपः परे अस्ति आम् वकारः रेपः परन्तु उपधायं भवेत् किल उपधा दीर्घः इकः उपधायाः ओके वकारान्तधातु नो रेफस्य चेत् रेफस्य उपधा अत्र इकारः एव हा रोः उपधा इत्युक्तम् वकारान्तधातु नो चेत् आम् रेफान्तधातु आम् यदा अस्ति आम् तस्मात् उपधायाः यः इकवर्णः अस्ति तस्य दीर्घः भवति इति एव सूत्रस्य विवरणं प्रायः आम् आम् मान्यः अस्तु अस्तु इदानीम् एकः शब्दः अस्माभिः प्रायशः बहुधा श्रूयते आशीर्वादः तत्र आशिषां वादः आशीर्वादः तत्र आशिस् शब्दः भवति तस्य आशीः आशिषौ आशिषः इत्यादि रूपाणि भवन्ति तत्र आशीः इति प्रयोगः साधनीयः अस्ति
तत्र हम्म, अग्रे वार्तिकमेकमस्ति आशासः क्वौ उपधायाः इत्थं वाच्यम् इति अस्ति। पश्यन्तु अत्र अर्थः उच्यते वदामि व्याख्यात्रापि विवरणं दत्तमस्ति। नाम आङ् उपसर्गपूर्वकः यः शासधातुः वर्तते खलु आशासः क्वौ क्वौ इति सप्तम्यन्तमस्ति क्विप् प्रत्यये परतः शास् इति यः धातुः अस्ति खलु तस्य यः आकारः अस्ति शकारोत्तरवर्ती आकारः तस्य स्थाने इकारादेशः भवति इति अस्य सूत्रस्य वार्तिकस्य अर्थः भवति। आम् तत्र सूत्रं कार्यं न करोति वा महोदय शास् इदं हलोः इत्यनेन। तन्न करोति तत्रैव अत्र पश्यन्तु व्याख्याता कथयतु आङ्ः शासु इच्छायाम् इति आत्मनेपदी इति अस्ति। आङ् उपसर्गपूर्वकः यः शास् धातुः अस्ति सः इच्छार्थकः भवति। तस्य शास् इदं हलोः इति इत्थं तु न भवति। कुतः अत्र परस्मैपदिनः एव शासेर्ग्रहणात् शास् इदं हलोः इत्यत्र शास् यः धातुः अस्ति तत्र परस्मैपदी शासधातुः एव गृहीतः वर्तते। अन्यथा आशास्तेः इत्यादावपि त्वापत्तेः आशास्ते आशास्ते इति यः प्रयोगः वर्तते तत्रापि इत्थं स्यात् अतः आशासः क्वौ इति विधिः। आशास्ते इति आत्मनेपदिरूपमेव अस्ति किल महोदय। आम् सः आत्मनेपदी अस्ति। परन्तु परस्मैपदी अस्ति अन्यथा आशास्ते इत्यादौ अपि हम्म। इत्वापत् इत्वौ आपत्तेः कुत्र आपत्तिः इति न अवगम्यते मया। नाम अत्र किमस्ति तत्र आङ् एतत् वार्तिकमस्ति आङ् शासु इच्छायाम् एकक्षणम् एतत् वार्तिकं स्यादेव कुत्रचित् आङ् क्वौ इति उक्तं क्वौ उपधायाः इत्थं वाच्यम्। क्वचित् अस्ति वार्तिकं तर्हि किं कथयति इति आत्मनेपदी नाम आङ् उपसर्गपूर्वकः शास् धातुः अस्ति सः आत्मनेपदी अस्ति इति आम् उक्तम् अस्तु। इच्छायाम् अर्थः हम्म अपि अस्ति तत्र हम्म इच्छायां गम्यमानायाम् आत्मनेपदी भवति। हम्म। शास इदं हलोः इति सूत्रं तु परस्मैपदस्य विषयः भवति। एकवारं तस्य अर्थमपि पश्यामः। शास इदं हलोः अत्रैव अस्ति तद्वार्तिकम् किं कथयति शासोदयिकारादेश अङि परतः हलादौ च किङिति हा कुतः इति चेत् तद् वदामि परस्मैपदत्वं कथं लभ्यते नाम शासिदं हलोः इति धातु इति सूत्रं यदा परस्मैपदप्रत्ययः परतः भवति तदा एव प्रवर्तते कुतः यतः अङि अङ्कस्य स्थाने आयाति च्लेः स्थाने आयाति केन आयाति पुषादिद्वादि लिजतः परस्मैपदेषु न अणिष्यदुसृगकर्तृचं नैव एतदपि अस्ति खलु द्युतादि लिजितः परस्मैपदेषु एकक्षणं तदेव खलु पुषादिद्युतादि लिजितः परस्मैपदेषु आम् चिलेः परत अनादेशः सत्यं तर्हि कदा परस्मैपदेषु अत्र अवधानं कुर्वन्तु नाम एते ते ये धातवः सन्ति तेभ्यः आ, सर्ति शास्त्यर्थिभ्यश्च क्षणमेकं सृशासु अनुशिष्टौ पश्यन्तु पुषादित्यादिति न अग्रिमं यत् सूत्रम् अस्ति शासु अनुष्टुः इत्येतेभ्यः परश्चर्य चङादेशः भवति इति परन्तु परस्मैपदे एव भवेत् खलु एभ्यश्चले स्यात् कर्तरि लुङि
अस्तु परस्मैपदेषु एकस्य अनुवर्तनमत्र भवति। एतदपि परस्मैपदे परतः एव करोति। अस्तु एकः एषः विषयः। अपरः कः? हलादौ ङिति। हलादिः ङित् प्रत्ययः यदा परतः भवति तदा अपि, यथा तप्रत्ययः क्तप्रत्ययः, अपि च तवतु प्रत्ययः, एवं रीत्या। नाम परस्मैपदात् इतरस्थले नाम आत्मनेपदे परतः शास इदङ्घलोः इति सूत्रेण इत्थं न क्रियते। एषः विषयः स्पष्टः खलु? कुतः तर्हि चेत् न कुतः चेत् परस् हम्म, अङ् अपि च हलादिः ङित् यः अस्ति सः परस्मैपद पदस्य विषयः अस्ति। हलादिः ङित् कदाचित् परस्मैपदस्य विषयः नापि स्यात्, यतः क्तप्रत्ययः क्तवतु प्रत्ययः, अनयोः आत्मनेपदत्वं परस्मैपदत्वं न भवति। आम्, तत्र अङ् परतः तदा एव लभ्यते यदा तस्मादपि परतः परस्मैपदः कश्चन परस्मैपदसंज्ञकः यदा प्रत्ययः भवति इति अस्ति। अण् इत्युक्ते प्रत्ययः अस्ति वा महोदय तत्र अण्? आदेशः, प्रत्ययः अपि अस्ति। चिलिः चिलिः इति विकरणप्रत्ययः खलु। हम्म, विकरणस्य स्थाने अङ् इति प्रत्ययः भवति। अस्तु। सम्यक्। आम्, तर्हि हम्म, अत्र आगच्छन्तु किमुच्यते। हम्म। शासनो इति आत्मनेपदे नाम आङ् शासु इच्छायाम् इति वार्तिकेन आङ् उपसर्गपूर्वकः धातुः शास् इति तु इच्छार्थकः भवति। सम्यक्। तर्हि कः विषयः? नाम शास् धातोः परतः परस्मैपदसंज्ञकः प्रत्ययः न भवति। यदा आङ् उपसर्गः भवति तदा आत्मनेपदप्रत्ययः एव भवति। आत्मनेपदे च परतः इत्थं न भवितुम् अर्हति शासैदङ्घलोः, यतः शासैदङ्घलोः इति तु परस्मैपदे परतः एव इत्थं कर्तुं शक्नोति इति अधुनैव अस्माभिः चर्चा कृता। यतः शासैदङ्घलोः इति यत् सूत्रम् अस्ति तत् सूत्रं केवलं परस्मैपदे प्रत्यये परतः एव इत्थं करोति इति। परस्मैपदे परतः इत्थस्य सः विषयः अस्ति इति। एवं खलु? आम् आं महोदय अवगतम्। अथ शासेदङ्गलोः इत्यनेन इत्थं न प्राप्तं भवति, अतः इदं वार्तिकम् अत्र वक्तुम् आपतितम्। किम्? आशासः क्वौ उपधायाः इत्थं वाच्यम्। एकः विषयः इतोपि बुद्धौ आयाति। मित्राणि शास्तीः मित्रशीः इत्यत्र तु शासेदङ्घलोः इत्यनेनैव खलु इत्थं कृतम् अस्माभिः। तदेव अस्ति न महोदय तत्र तु। हम्म। हा, अस्तु अस्तु अस्तु। तर्हि तत्रापि क्विप् प्रत्ययः अस्ति न? परन्तु क्विप् परस्मैपदसंज्ञकः न भवति खलु। सत्यं। यः तत्र अत्र तत्र सिद्धान्तः एषः अस्ति, अहं वदामि। सिद्धान्तः एषः अस्ति, यत् शास इदङ्घलोः इति सूत्रं यत्र आत्मनेपदनिमित्तं वर्तते किमपि तत्र प्रवृत्तं न भविष्यति। आत्मनेपदनिमित्तं यत्र नास्ति तत्रैव तस्य प्रवृत्तिः भविष्यति। तत्र परस्मैपदं भवतु अथवा न भवतु, एवमत्र बोधः प्राप्तव्यः। आङ् उपसर्गपूर्वकः शासधातुः आत्मनेपदविषयं भजते। यद्यपि आशीः इति यः प्रयोगः अस्माभिः साधयिष्यते तत्रापि आत्मनेपदप्रत्ययः नास्ति खलु। तत्र तु क्विप् प्रत्ययः करिष्यते, ततः आशीः इति रूपं साधयिष्यते। एवं खलु। आत्मनेपदप्रत्ययः तु तत्रापि नास्ति, परन्तु आत्मनेपदार्थं निमित्तानि सन्ति तत्र। कानि? आङ् आङ् उपसर्गपूर्वकः शासधातुः आत्मनेपदत्वं भजते। आत्मनेपदत्वं यद्यपि नास्ति
सिद्धान्तः कः अत्र आविष्क्रियते? आत्मनेपदनिमित्तानि यदा भविष्यन्ति शासधातोः सन्दर्भे आङ् उपसर्गे सति, तदा शासिदङ्गलोः इत्यनेन इत्थं न, परन्तु तदर्थम् इत्थवचनं पृथक्तया वक्तव्यम्। तदर्थम् आशासः को उपधायः इत्थं वाच्यम् इति अस्ति। आत्मनेपदनिमित्तानि यत्र न सन्ति मित्रशीः इत्यादिषु, तत्र तु शासिदङ्गलोः इत्यनेन निमित्तं भवितुम् अर्हति। अग्रिमम् अत्र चिन्तनमिदमस्ति यत् आत्मनेपदनिमित्तं यदि अस्ति, परन्तु साक्षात् आत्मनेपदप्रत्ययः परतः नास्ति, तदापि शासीनङ्घलोः इत्यनेन यदि इत्थं क्रियते तर्हि अनिष्टता का? न न न न, अङ्हलोः इत्युक्तं खलु। अत्र तु न अङ् अस्ति न च हल् अस्ति इत्यपि अस्ति विषयः। महोदय तत्र फलादि किं न न, परन्तु अस्ति खलु। यथा गते मित्रशीः इत्यत्र शासीदङ्घलोः इत्यनेनैव खलु इत्थं कृतम् अस्माभिः। कुतः? यतः परतः क्विप् अस्ति। यद्यपि सर्वलोपं प्राप्तवान् सः क्विप्, परन्तु हलादिः किङित् तु अस्ति एव खलु। महोदय अन्यः विषयः अपि अस्ति न तत्र शास्त्रा तु त्रिविधम् अस्ति न द्विविधम् अस्ति शास् इच्छायां शास् अनुशिष्टौ इति अस्ति हा एकस्मिन् शास् इच्छायां तु आत्मनेपदी अस्ति शास् अनुशिष्टौ इत्यस्मिन् तु परस्मैपदी धातुः अस्ति हा, तदपि अस्ति, तदपि। हाँ अतः तत्र मित्रशीः इत्यस्मिन् इच्छायां नास्ति प्रायः अतः तत्र परस्मैपदीरूपमेव शास् इदं हलो इत्यस्मिन् परस्मैपदी धातुः स्वीकृतं प्रायः हम्म। हा, तथा भवितुमर्हति। किम् अस्ति अत्र पश्यन्तु, आङ्ः शासु इच्छायाम् आत्मनेपदी तस्य शासिनङ्गलोः इति इत्थं तु न भवति, तस्य परस्मैपदिनः एव शा हाँ अत्र परस्मैपदिनः श्- शासिरग्रहणम्, अन्यथा आशास्ते इत्यादावपि इत्वा पत्तिः, अतः हाँ आशासः क्वापि सत्यं को प्रायः इति न। हाँ प्रायः शास् इदं हलोः इत्यस्मिन् शास् अनुशिष्टौ इत्यस्यैव ग्रहणमस्ति इच्छायाम् इत्यस्य ग्रहणं नास्ति इति कारणात् इच्छायाः यदि आशीः इति रूपं साधनीयमस्ति तत्र तु वार्तिकस्य प्रयोगः भवेत् वा इति मम संशयः आशासः को, यथा द्विधा अत्र भवत्या अधुना उक्तं खलु शासधातोः विषये। इच्छायामस्ति अदादिगणः आत्मनेपदी, अनुशिष्ट्यर्थकः अस्ति अदादि, एषः अपि अदादौ एव वर्तते। अस्तु, तर्हि सम्यक्। तर्हि परन्तु आम् उपसर्गः अत्र ग्रन्थकारेण उच्यमानः अस्ति खलु, शासु इच्छायाम् एकक्षणं, शास इदं खलु, कौ च शासः इत्थं भवति उक्तम् आङ् पूर्वाच्च। अनुशिष्टो यद् स्वीकृतं महोदय शास् इदं हलो इच्छायाम् इत्यत्र न भवति शास् अनुशिष्टौ इत्यस्मिन् तत्र एस् सी वासु मध्ये लिखितं तत्र अनुशिष्टौ शास् धातु एव स्वीकृतः अस्ति इति कारणात् तत्र परस्मैपदी इत्यस्यैव ग्रहणं भवति परन्तु अन्य आत्मनेपदी इत्यस्य न भवति श्रूयते वा आमां, श्रूयते श्रूयते श्रूयते। हा तत्र अष्टाध्यायी मध्ये लिखितम् अतः तत्र वार्तिकम् आवश्यकं वा इति मम चिन्तनम् अस्ति कस्मिन् सूत्रे लिखितं? तदेव सूत्रं पश्यतु महोदय अ, शासिदं हलोः तदेव अस्ति प्रथमसूत्र हा तस्मिन्नेव एस् सी वासु मध्ये लिखितं अधोभागे दिस् इस् उपरि उपरि गच्छतु द रूट् ang the second and not the bhavadi first adadi ichhayam therefore not here ashaste ashase adhobhage asti mahoday adhobhage ha the root shas is that root which takes ang root is namely secondly adadi gana shishto
नाट् द भवादि फस्ट् अदादि शास् अदादि इच्छायाम् इत्यस्य स्वीकारः नास्ति परन्तु शास् अनुशिष्टौ इत्येव स्वीकारः अस्ति इति लिखितम् इति कारणात् तत्र भेदः भवति। हा काशिकायामपि लिखितं महोदय यस्मात् शासेर् तत्र काशिकायां लिखितं यस्मात् शासेर् तस्मात् अनन्तरं हा तस्मात् अनन्तरं न न अन्तिमं पूर्वं वाक्यं यस्मात् शासेर् इयं विहितः शासु अनुशिष्टौ इति तस्यैव वेदं ग्रहणम् इष्यते आङ् शासु इच्छायाम् इत्यस्य न भवति। मित्रशीः इत्यत्र यस्मात् शास् लिखितं अङ् विहितः शास् धातु सत्यं अङ् विहितः शासनं इति तस्य एव इदं ग्रहणम् इष्यते आङ्शासु इच्छा इत्यस्य न भवति आशास्ति आशासु कुत् प्रत्ययः तु तस्यापि भवति इति वक्तव्यम्। अस्तु एकवारं अ, शास इदं हलोः मित्रशीः इत्यत्र कृतम् इत्थम् अस्य कृते अङ् अथवा हल् परतः अपेक्षितः इति खलु उच्यते। अत्र पश्यन्तु अङि अङः प्रसङ्गः तु अस्माकम् अधुना अत्र प्रकरणे नास्ति हलादिः क्ङित्तु परतः अस्ति सः आम् कः आम् सः अस्ति क्विप् समीचीनम् सत्यं सः महोदय अस्ति हलादिक्विप् अस्ति। अतः अत्र क्रियते तर्हि तत्र आङ् उपसर्गपूर्वकः यः शास् धातुः अस्ति येन आशीः इति रूपं साधयिष्यते तत्रापि वयं क्विप् च इत्यनेन क्विपमेव खलु कुर्मः अतः सः क्विप् अपि हलादि क्विप् एव अस्ति। परन्तु धातुः भिन्नः अस्ति न। हा तदेव तदेव यतः आङ् उपसर्गपूर्वकः यः शास् धातुः अस्ति सः पदत्वं भजते इति खलु उच्यते। सत्यं तर्हि यदि वयम् अत्र पदिनं धातुमेव स्वीकर्तुं न शक्नुमः वा आशीः तु इच्छायाम् अस्ति न आशीर्लिङ्गार्थे अस्ति न इच्छा अस्ति न अनुशिष्टौ इति अर्थे कथं भवति। न आङ् उपसर्गपूर्वकादेव अर्थभेदः भवितुमर्हति खलु सत्यं अपि आशीः एतस्य अर्थः कः इच्छा इति अर्थः नास्ति खलु आङ् उपसर्गपूर्वकात् अत्रापि अर्थभेदः भवति खलु आशास् नाम आशीर्वादः अथवा आशीर्वचनम् हा तत्र आशंसनम् इच्छा अस्ति न आशीर्वादे इच्छा नास्ति वा। आशंसनम् इति भवति खलु सत्यं परन्तु अनुशासनं नास्ति किल तत्र अनुशिष्टौ इति अर्थे अस्ति परन्तु अनुशासनं नास्ति किल अत्र तदेव यदि वदामि तदेव वदामि तत्र आङ् उपसर्गपूर्वकात् तत्रापि अर्थभेदः भवितुमर्हति खलु यदि भवितुम् अनुशिष्ट्यर्थक अर्हति अनुशिष्ट्यर्थकः धातुः स्वीकृतः शास् इति तर्हि आङ् उपसर्गयोजनेन किं तत्र आशि धातोः परिवर्तनं आशंसनार्थः न भवितुमर्हति वा आशिः नाम आशंसनं किसि आशीर्वादेन तत्र तथा तत्रापि अर्थः भवितुमर्हति खलु भवितुम् अर्हति महोदय अतः परन्तु धातुद्वयमस्ति न तत्र अनुशिष्टौ इच्छायाम् इति धातुद्वयम् एकस्मिन् तु आत्मनेपदी अस्ति एकस्मिन् परन्तु इच्छा तु आत्मनेपदी भवति न परस्मैपदी धातु न भवति न तथा तदेव नास्ति तथा नास्ति इच्छा आत्मनेपदी एव भवति आत्मनेपदधातुसन्दर्भे एव भवति परस्मैपदधातुसन्दर्भे न भवति इति कथम् नास्ति वा अस्तु तथा कोऽपि नियमः नास्ति एतत्तु अत्र एकं तु शक्यते वक्तुं यतः किमुक्तं नाम आशासः को उक्तः याः इत्थं वाच्यमिति उक्तं खलु तत्र व्याख्यातृभिः यः हेतुः प्रदर्श्यते अत्र पश्यन्तु आत्मनेपदी नाम आङ् उपसर्गपुरुषास् धातुः इच्छायाम् आङ् उपसर्गपूर्वकः शासधातुः इच्छायाम् इति वार्तिकेन उच्यते वा
तत्र आङ् तथा उपसर्ग। वस्तुतः तथापि नास्ति खलु। अत्र पश्यन्तु, शासधातुः अस्माभिः वदनं द्विधः स्वीकृतः। शासु इच्छायां स्वतन्त्रः शासधातुः अपि इच्छार्थकः अस्ति खलु। हा तदस्ति, परन्तु अष्टाध्याय्यां तु आशास्ते इति एव दत्तमस्ति। कुत्र? आश रूपाणि वा? रूपाणि तु आशास्ते आशासे आशास्ये आशासे इति दत्तमस्ति, आङ् उपसर्गपूर्वक एव दत्तमस्ति महोदय। हा तर्हि तु अत्र, तर्हि तु नियमविशेषः कश्चन द्रष्टव्यः। अत्र एकक्षणं। प्रायेण अयम् आङ् पूर्वः, कुत्रचित् प्रपूर्वकः अपि प्रयोगः दृश्यते, यथा नमो वाकं प्रशास्महे इति उत्तरायणः। अस्तु, आङ् पूर्वकः एव एषः प्रयुज्यते इति अस्ति। तदर्थम् इण्गतौ, इण्गतौ इति धातु हा, तद्वत् इति भवति वा? अस्तु। अस्तु, तदर्थम् इदं वचनमपि अस्ति, आङ्ः शासु इच्छायाम्। आङ् पूर्वकः शास् धातु इच्छार्थकः भवति, स च आत्मनेपदी भवति। सम्यक्, भवतु, एतत् स्वीकुर्मः। तस्य शास् इदङ्गलो इति इत्थं न भवति। अत्र परस्मैपदिनः एव शासेरग्रहणात्। कुत्र? शासधातोः, धातुः यदा परस्मैपदी भविष्यति, अथवा यः शासधातुः परस्मैपदी अस्ति, तस्य एव इत्थम् एतेन कर्तुं शक्यते। सम्यक्। तत्र आम् आम्, हेतवः दर्शिताः स्पष्टमस्ति, एव। अधुना अधुना हा, स्पष्टमस्ति महोदय। यतः तत्र अङ् अथवा हलादिकम् इत्यतः परतः भवति तदा इत्यादिकम्। अन्यथा आशास्ते इत्यादावपि इत्त्वापत्तेः, अन्यथा आशास्तेः इत्यत्रापि इत्त्वं स्यात् इति अस्ति आपत्तिः। यदि अस्तु अस्तु। शासितङ्गलो इत्यनेन अत्रापि इत्थं कृतं, कुत्र? येन अस्माभिः वार्तिकेन क्रियमाणं वर्तते, आशासः क्वौ इत्यनेन, तर्हि तु आशास्ते इत्यत्रापि इत्थं स्यात्। तर्हि आशिष्टे, आशिष्टे किमपि एवम् अनिष्टं रूपं स्यात्। अतः अन्यत्रापि व्यवस्था द्रष्टव्या अस्ति इति कारणतः प्रकृते शासितङ्गलोः इत्यनेन इत्थं न वक्तव्यं, तदर्थं वचनं किमपि पृथक् करणीयं। विशेषेण क्वौ, क्विप् प्रत्यये परतः आङ् उपसर्गपूर्वकः शासः इत्थं वक्तव्यम्। एवं रीत्या अन्यान् सर्वान् विचारान् पुरस्कृत्य अत्र बुद्धिः करणीया भवति। किञ्चित् विचारः अस्ति भ्रामकः, परन्तु अन्यान् अपि विषयान् अत्र सप्रयोजनं स्वीकृत्य चिन्तनं कुर्मः चेत् विषयः स्पष्टतां गच्छेत् इति चिन्तयामि। अवगतं वा मान्यः? भ्रमाय जातम्। न न, भ्रमः नास्ति, तत्र आशास्ते इत्यपि इत्थं जायते इति कारणात् तत्र आम् शास् इदं हलोः इत्यस्मिन् शास् अनुशिष्टौ इत्यस्यैव ग्रहणं जातं, न तु शास् इच्छायाम् इति। आम्, तथा। अतः तत्र तस्य सूत्रस्य प्रवृत्तिः न जातः आशीः इत्यस्मिन्, अतः तत्र वार्तिकं रचितं वार्तिककारेण। तदेव, तदेव इति अस्ति। सम्यक् एव। हम्म। तर्हि आशीः इत्यस्य तु रूपसिद्धिः स्पष्टा एव खलु। नाम आङ् पूर्वकाशास् धातोः क्विप् च इत्यनेन क्विप्, आ, तस्य सर्वलोपः भवति। आशासः को उपधाया इत्थं च आशिस् इति जायते। तदनन्तरं तदेव ससजुषोरुः इति रुत्वं रोरुपधाय दीर्घ इति दीर्घः सुलोपः रेफस्य विसर्गः आशीः, आशीः आशिषौ आशिषः इत्यादीनि रूपाणि अत्र भवन्ति। समीचीनं महोदय। अग्रे कथ्यते इत्वोत्वे गीः पूः। तत्र गीः घ्रीनिगरणे इति धातुः भवति। पश्यन्तु, घृ धातुः क्विपि, तदनन्तरं ऋत इत्वे, नाम घृ क्विपः सर्वलोपः भवति। घृ इत्यस्य कृतद्धितमासाश्च इत्यनेन प्रातिसंज्ञा भवति सुप्रत्यय। ऋत इद्धातोः इत्यनेन ऋकारस्य स्थाने इकारादेशः भवति, स च उर्णरपरः इत्यनेन रपरं स्वीकृत्य आगच्छति। अतः इर् इति जायते। का स्थितिः जाता? इर्सु हल्ङ्याभ्यधिकासु विवृतं हल इत्यनेन सोर्लोपः गिर् इति जायते। रोर्बुधाय दीर्घिक इत्यनेन दीर्घ भवति गीः, गीः गिरौ गिरः इत्यादीनि रूपाणि भवन्ति। एवमेव भृ धातुः अस्ति। भृ धातोः क्विप् भवति, तस्य सर्वलोपः उदोष्ठ्यपूर्वस्य इत्यनेन सूत्रेण ऋकारस्य स्थाने उत्वं भवति। इदञ्च इदमपि रेफं परतः स्वीकृत्य आयाति। उर् इति जायते। पुर् सुलोपः उपधादीर्घः रोरुपधादीर्घः इत्यनेन पूः पुरौ पुरः इत्यादीनि रूपाणि अत्र भवन्ति मान्याः।
तर्हि ऊः इति स्त्रीलिङ्गवाचकशब्दः अस्ति महोदय। गिर् अपि पुर् अपि शब्दद्वयमपि स्त्रीलिङ्गे अस्ति किल? स्त्रीलिङ्गे एव भवितुमर्हति। क्विप् प्रत्ययानुरोधेन अत्र अनयोः अपि कथनं कृतम्। तर्हि अद्य तावता अलम्। आम् आम् महोदय, सम्यक् अस्ति। अस्तु तर्हि अग्रिमे पाठे अग्रिमं सूत्रं पश्यामः। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसवितर्दुरितानि भरासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभरहर्दुदम् तोष्टुयमानोऽप्यमनोऽपि भृगुजयते तरान् पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च वैयाकरणसिद्धान्तकौमुदीत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य एषः त्रिषष्टः पाठः अस्मत्क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। शुभदिनम्।